चिद्भास्करवर्मा च यशोधर्मा च भुवनचित् श्रीकृष्णदेवरायश्च ललितादित्य उद्बलः मुसुनूरीनायकौ तौ प्रतापशिवभूपतिः रणजित्सिंह इत्येते वीरा विख्यातविक्रमाः वैज्ञानिकाश्च कपियः कणादश्रुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरस्तुतेः नागार्जुनो भरद्वाज आर्यभट्टो वसुर्बुधः देयो वेङ्कटरामश्च विज्ञारामानुजादयः रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थो रवीन्द्रश्च विवेकानन्द उद्यशाः दादाबाई गोपबन्धुः तिलको गान्धिरावृताः रमणो मालवीयश्च श्रीसुब्रह्मण्य भारती सुभाष प्रणमानन्दः क्रान्तिवीरो विनायकः ठक्करो भीमरावश्च फुले नारायणो गुरुः संघशक्ति प्रणेतारौ केशवो माधवस्तथा स्मरणीया सदैवैते नवचैतन्यदायकाः अनुक्ता हे भक्ता प्रभुचरण संसक्त हृदयाः अनिर्दिष्टा वीरा अधिसमरमुद्वस्तरिपमः समाजोदक्तारः सुनीतकर विज्ञान निपुणाः नमस्तेभ्यो भूयात् सकल सुजनेभ्य प्रतिदिनम् इदमेकात्मका स्तोत्रम् श्रद्धया यः सदा पठेत् स राष्ट्रधर्मनिष्ठावान् अखण्डं भारतं स्मरेत् भारत माता की जय। ಧನ್ಯವಾದಗಳು.